दशमस्कन्धः अथ 370तमोऽध्यायः 73rd chapter. श्रीशुक उवाच अयुते द्वेषतान्यष्टौ लीलया युधि निर्जिताः ते निर्गता गिरिद्रोण्यां मलिनामलवाससः क्षुक्षामा शुष्कवदनाः संरोधपरिकर्षिताः ददृशुस्ते गणश्यामं पीतकौशेयवाससं श्रीवत्सागं चतुर्बाहुं पद्मगर्भारुणेक्षणं चारुः प्रसन्नवदनं स्फुरन्मकरकुण्डलं पद्महस्तं गदाशङ्करथाङ्गैरुपलक्षितं किरीटहारकटककटिसूत्राङ्गदाचितं भ्राजद्वरमणिग्रीवं निवीतं वनमालया पिबन्त इव चक्षुर्भ्यां लिहन्त इव जिह्वया जिग्रन्त इव नासाभ्यां रम्भन्त इव बाहुभिः प्रणेमुर्हतपाप्मानो मूर्धभिः पादयोर्हरेः कृष्णसन्दर्शनाह्लादध्वस्तसंरोधनक्लमाः प्रशशंसुः हृषीकेशं गेभिः प्राञ्जलयो नृपाः राजान ऊचुः नमस्ते देवदेवेश प्रपन्नार्तिहराव्यय प्रपन्नान् पाहि न कृष्ण निर्विन्नान् घोरसंसृतेः नैनं नाथान्वसूयामो मागधं मधुसूदन अनुग्रहो यद्भवतो राज्ञां राज्यच्युतिर्विभो राज्यैश्वर्यमदुन्नद्दहानस्वेयो विन्दते नृपः त्वन्मायामोहितो नित्या मन्यते सम्पदोचनाः मृगतृष्णां यथा बाला मन्यन्त उदकाशयम् एवं वैकारिकीं मायाम् अयुक्ता वस्तु चक्षते वयं पुरा श्रीमदनष्टदृष्टयो जिगीषयास्या इतरेतरस्पृधः ग्रन्थः प्रजास्वा अतिनिर्घृणाः प्रभो मृत्युं पुरस्त्वा विगणय्य दुर्मदाः त एव कृष्णाद्यगभीररंहसा दुरन्तवीर्येण विचालिताः श्रियः कालेन तन्वा भवतोऽनुकम्पया विनष्टदर्पाश्चरणौ स्मरामते अथो न राज्यं मृगतृष्णिरूपितं देहेन शश्वत्पततारुजाम्बुवा उपासितव्यं स्पृहयामहे विभो क्रियाफलं प्रेत्य च कर्णरोचनं तं नः समादिशोपायं येन ते चरणाब्जयोः स्मृतिर्यथा न विरमेत् अपि संसरतामिह कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीशुक उवाच संस्तूयमानो भगवान् राजभिर्मुक्तबन्धनैः तानाह करुणस्तात शरण्यः श्लक्ष्णया गिरा श्रीभगवानुवाच अद्य प्रभृतिवो भूपा मय्यात्मनि अखिलेश्वरे सुदृढा जायते भक्तिः बाढमाशंसितं तथा दिष्ट्या व्यवसितं भूपा भवन्तरितभाषिणः श्रियैश्वर्यमदोन्नाहं पश्य उन्मादकं नृणाम् ऐहयो नहुषो वेणः रावणो नरकोपरे श्रीमदाद्भ्रंशितास्ताना देवदैत्यनिरीश्वराः
भवन्त एतद्विज्ञाय देहाद्युत्पाद्यमन्तवत् मां यजन्तो अध्वरैर्युक्ताः प्रजाधर्मेण रक्षथ सन्तन्वन्तः प्रजातस्तून् सुखं दुःखं भवाभवौ प्राप्तं च सेवन्तो मच्चित्ता विचरिष्यथ उदासीनाश्च देहादौ आत्मा रामाधृतव्रताः मय्यावेश्य मनः संयं मामन्ते ब्रह्म यास्यथ श्रीशुक उवाच इत्यादिश्य नृपान् कृष्णः भगवान् भुवनेश्वरः तेषां न्ययुङ्क्तपुरुषान् स्त्रियो मज्जनकर्मणि सपर्यां कारयामास सह देवेन भारत नरदेवोचितैर्वस्त्रैः भूषणैस्रग्विलेपनैः भोजयित्वा वरान्नेन सुस्नातान् समलङ्कृतान् भोगैश्च विविधैर्युक्तान् ताम्बूलाधीन् नृपोचितैः ते पूजिता मुकुन्देन राजानो मृष्टकुण्डलाः विरेजुर्मोचिता क्लेशात् प्रावृडन्ते यथा ग्रहाः रथान् सदश्वान् आरोप्य मणिकाञ्चनभूषितान् प्रीणय्य सुनृतैर्वाक्यैः स्वदेशान् प्रत्ययापयत् त एवं मोचिता कृष्णात् कृष्णेन सुमहात्मना ययुस्तमेव ध्यायन्तः कृतानि च जगत्पतेः जगदुः प्रकृतिभ्यस्ते महापुरुषचेष्टितं यथान्वशा सद्भगवान् तथा चक्रुरतन्त्रिताः जरासन्धं घातयित्वा भीमसेनेन केशवः पार्थाभ्यां संयुतः प्रायात् सह देवेन पूजितः गत्वा ते काण्डवः प्रस्थं शङ्खान् दद्मुर्जितारयः हर्षयन्तः स्वसुहृदो दुर्हृदां च मुखावहाः तच्छ्रुत्वा प्रीतमनस इन्द्रप्रस्थनिवासिनः मेनिरे मागधं शान्तं राजा चप्तमनोरथः अभिवन्द्यात राजानं भीमार्जुनजनार्दनाः सर्वमाश्रावयाञ्चक्रुः आत्मना यदनुष्ठितं निशम्य धर्मराजस्तत् केशवेनानुकम्पितम् आनन्दाश्रुकलामुञ्जन् प्रेम्णा न उवाच किञ्चन। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे कृष्णात् आगमने त्रिसप्तितमोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।